ॐ ऐं ह्रीं क्लीं मनोज्ञमणिकुण्डला महिचक्रराजालयां मनोबुद्धिं विहारिणीं परशिवस्य वामा महाहरिमुखा मरप्रमतपादपीं गृहां महात्रिपुरसुन्दरीं मनसि भावये सन्ततं मतमुङ्गिपूजायाम् मथितपामसङ्घां जवा मदारुणीतलोचनां मदमुखानिवार्णिप्पिनीं मनस्सूयमीनां सदा स्थितिविहारिणीं मोदतो महात्रिपुरसुन्दरीं मनसि भावये सन्ततं विचित्रकविताप्रदां नवतु विलम्बं विना विधीर विधिरहरिवन्दिता विधिनिषेधसत्ता विनायक विभाव सद्भवा भिवाजीश्वर्यवया महात्रिपुरसुन्दरीं मनसि भावये सन्ततं विनिन्दिवाभरि विटसहस्रगर्वाननां विनिरमज्जगत्रयीं विधुसमातमन्दस्मिताम् विबोधनपटिसयिं विनन्तसन्तते सत्वरं महात्रिपुरसुन्दरी मनसि भावये सन्ततं विनानचरमणि विहितापादसेवाम् मुदा विशालनयनाम्बुजां विशुद्धि सरसीरुहे कृतयजासनां सर्वदा महात्रिपुरसुन्दरी मनसि भावये सन्ततम् विरागजननसेवितां सेवितां विमलबुद्धिसन्दायिनीं विराधयी पूजिता विधिधरभुजोज्ज्वलां विरञ्चि हरि सुन्दरि हलितचामराविजनाम् महात्रिपुरसुन्दरिं मनसि भावये सन्ततं महात्रिपुरसुन्दरीम् मनसि भावये सन्ततम् ऐं ह्रीं क्लीं महात्रिपुरसुन्दरी देव्यै नमो नमः ॐ ऐं ह्रीं क्लीं मनोज्ञमणिकुण्डला महिचक्रराजालयां मनोबुद्धिं विहारिणीं परशिवस्य वामा महाहरिमुखा मरप्रमतपादपे गृहां महात्रिपुरसुन्दरीं मनसि भावये सन्ततं मदमुङ्गिपूजायां मथितपामसङ्घां जवां मदारुणीतलोचनां मदमुखानिवार्निप्पिनीं मनस्सूयमीनां सदा स्थितिविहारिणीं मोदतु महात्रिपुरसुन्दरीं मनसि भावये सन्ततं विचित्रकविताप्रदा नवतु विलम्बं विना विधिरहरिवर्दिता विधिनिषेधसत्ता रचिता विनायकविभावसद्भवा भिवाजीष्वार्यया मनसि भावये सन्ततम् विनिन्दिवाभरे विठसहस्रगरवाननां विनिरमज्जगत्रयिं विधुसमादमन्दस्मिता विबोधनपटिशय विनन्त सन्तते सत्वरं महात्रिपुरसुन्दरिं मनसि भावये सन्ततं विनानचरमणि विहितापादसेवा मुदा कुशाम् विधृतचापपाशाङ्कुशां सरसीरुहे कृतयजासनां सर्वदा महात्रिपुरसुन्दरीं मनसि भावये सन्ततं विरागजननसेवितां विमलबुद्धिसन्दायिनीं विराधयी पूजितां विधिधर हरे विरञ्चिहरिसुन्दरी हलितचामराविजना महात्रिपुरसुन्दरीं मनसि भावये सन्ततं महातृपुरसुन्दरीं मनसि भावये सन्ततम् ऐं ह्रीं क्लीं महात्रिपुरसुन्दरी देव्यै नमो नमः ॐ ऐं ह्रीं क्लीं मनोज्ञमणिकुण्डला महिचक्रराजालयाम् मनो बुद्धिं विहारिणीं परशिवस्य वामा महाहरिमुखा मरप्रमतपादपीं गृहाम् महात्रिपुरसुन्दरीं मनसि भावये सन्ततं मतमुङ्गिपूजायां मथितपामसङ्घां जवा मदारुणीतलोचनां मदमुखानिवार्णिप्पिनीं मनसूयमीनां सदा स्थितिविहारिणीं मोदतो महात्रिपुरसुन्दरी मनसि भावये सन्ततं विचित्रकविताप्रदां नवतु विलम्बं विना विधिरहरिवन्दिता विधिनिषेधसत्ता विनायकविभावसुद्भवा भिवायीश्वार्यवया महात्रिपुरसुन्दरिं मनसि भावये सन्ततं विनिन्दिवा भरे विटसहस्रगरवाननां विनिरमज्जगत्रयिं विधुसमादमन्दस्मिताम् विभोधनपटिषयिं विनन्तसन्तते सत्वरम् िपुरसुन्दरीं मनसि भावये सन्ततं विनाचरमणि विहितापादसेवाम् मुदां विशालनयनाम्बुजां कुशां विशुद्धिसरसीरुहे कृतयजासनां सर्वदा महात्रिपुरसुन्दरीं मनसि भावये सन्ततम् विरागजननसेवितां विमलबुद्धिसन्दायिनीं विराधयी पूजितां विधिधरभुजोज्ज्वलां विरञ्चिहरिसुन्दरी कलितचामराविजनां महात्रिपुरसुन्दरीं मनसि भावये सन्ततं महात्रिपुरसुन्दरीं मनसि भावये सन्ततम् ऐं ह्रीं क्लीं महात्रिपुरसुन्दरी देव्यै नमो नमः ॐ ऐं ह्रीं क्लीं मनोज्ञमणिकुण्डला महिचक्रराजालयां मनोबुद्धिं विहारिणीं परशिवस्य वामा महाहरिमुखा मरप्रमतपादपीं िपुरसुन्दरीं मनसि भावये सन्ततं मतमुङ्गिपूजायां मथितपामसङ्घां जवा मदारुणीतलोचनां मदमुखानिवार्णिप्पिनीं मनसूयमीनां सदा स्थितिविहारिणीं मोदतो महात्रिपुरसुन्दरीं मनसि भावये सन्ततम् विचित्र कविताप्रदा नवतु विलम्बं विना विधिर हरिवर्दिता विधिनिषेधसत्ता रचिता विनायकविभावसुद्भवा भिवाजीश्वार्ययाम् मनसि भावये सन्ततं विनिन्दिवाभरि विठसहस्रगरवाननाम् विनिरमज्जगत्रयिं विधुसमादमन्दस्मिता विनन्तसन्तते सत्वरं महात्रिपुरसुन्दरी मनसि भावये सन्तरमणि विहितापादसेवाम् मुदां विशालनयनाम्बुजां विधृतचापपाशाङ्कुशां विशुद्धि विशुद्धिसरसीरुहे कृतयजासनां सर्वदा महात्रिपुरसुन्दरीं मनसि भावये सन्ततं विरागजननसेवितां विमलबुद्धिसन्दायिनीं विराधयी पूजितां विधिधरभुजोज्ज्वलां विरञ्चि हरिसुन्दरी हलितचामराविजनां महात्रिपुरसुन्दरिं मनसि भावये सन्ततम् महात्रिपुरसुन्दरीं मनसि भावये सन्ततम् ऐं ह्रीं क्लीं महात्रिपुरसुन्दरी देव्यै नमो नमः ॐ ऐं ह्रीं क्लीं मनोज्ञमणिकुण्डलामहिचक्रराजालयां मनोबुद्धिं विहारिणीं परशिवस्य वामा महाहरिमुखा मरप्रमतपादपे गृहां महात्रिपुरसुन्दरीं मनसि भावये सन्ततं मदमुङ्गिपूजायां मथितपामसङ्घां जवां मदारुणीतलोचनां मदमुखानिवार्निप्पिनीं मनस्सूयमीनां सदा स्थितिविहारिणीं मोदतु महात्रिपुरसुन्दरीं मनसि भावये सन्ततं विचित्रकविताप्रदा नवतु विलम्बं विना विधिरहरिवर्दिता विधिनिषेधसत्ता रचिता विनायकविभावसद्भवा भिवाजीष्वार्यया महात्रिपुरसुन्दरिं मनसि भावये सन्ततम् विनिन्दिवाभरे विटसहस्रगरवाननां विनिरमज्जगत्रयिं विधुसमातमन्दस्मितां विबोधनपटिषयिं विनन्तसन्तते सत्वरं महात्रिपुरसुन्दरिं मनसि भावये सन्ततं विनानचरमणि विहितापादसेवा मुदा विशालनयनाम्बुजां विधृतचापपाशाङ्कुशां सरसीरुहे कृतयजासनां सर्वदा महात्रिपुरसुन्दरीं मनसि भावये सन्ततं विरागिजननसेवितां विमलबुद्धिसन्दायिनीं विराधयी पूजिताम्, विधिधर हरे विरञ्चिहरिसुन्दरी हलितचामराविजना महात्रिपुरसुन्दरीं मनसि भावये सन्ततं महातृपुरसुन्दरीं मनसि भावये सन्ततम् ऐं ह्रीं क्लीं महात्रिपुरसुन्दरी देव्यै नमो नमः ॐ ऐं ह्रीं क्लीं मनोज्ञमणिकुण्डला महिचक्रराजालयाम् मनो, मनो बुद्धिं विहारिणीं परशिवस्य वामा महाहरिमुखा मरप्रमतपादपीं गृहां महात्रिपुरसुन्दरीं मनसि भावये सन्ततं मतमुङ्गिपूजायां मथितपामसङ्घां जवा मदारुणीतलोचनां मदमुखानिवार्णिप्पिनीं मनसूयमीनां सदा स्थितिविहारिणीं मोदतो महात्रिपुरसुन्दरीं मनसि भावये सन्ततं विचित्रकविताप्रदां नवतु विलम्बं विना विधिरहरिवन्दिता विधिनिषेधसत्ता विनायकविभावसुद्भवा भिवायेश्वार्यया महात्रिपुरसुन्दरिं मनसि भावये सन्ततं विनिन्दिवा भरे विटसहस्रगरवाननां विनिरमज्जगत्रयिं विधुसमादमन्दस्मिताम् विभोधनपटिषयिं विनन्तसन्तते सत्वरम् िपुरसुन्दरीं मनसि भावये सन्ततं विनानचरमणि विहितापादसेवाम् मुदां विशालनयनाम्बुजां विधृतचापपाशाङ्कुशां सरसीरुहे कृतयजासनां सर्वदा महात्रिपुरसुन्दरीं मनसि भावये सन्ततम् विरागजननसेवितां विमलबुद्धिसन्दायिनीं विराधयी पूजितां विधिधरभुजोज्ज्वलां विरञ्चिहरिसुन्दरी कलितचामराविजनां महात्रिपुरसुन्दरीं मनसि भावये सन्ततं महात्रिपुरसुन्दरिं मनसि भावये सन्ततम् ऐं ह्रीं क्लीं महात्रिपुरसुन्दरी देव्यै नमो नमः ॐ ऐं ह्रीं क्लीं मनोज्ञमणिकुण्डला महिचक्रराजालयां मनोबुद्धिं विहारिणीं परशिवस्य वामा महाहरिमुखा मरप्रमतपादपीं महात्रिपुरसुन्दरीं मनसि भावये सन्ततं मतमुङ्गिपूजायां मथितपामसङ्घां जवा मदारुणीतलोचनां मदमुखानिवार्णिप्पिनीं मनसूयमीनां सदा स्थितिविहारिणीं मोदतो महात्रिपुरसुन्दरीं मनसि भावये सन्ततं विचित्रकविताप्रदा नवतु विलम्बं विना विधिरहरिवर्दिता विधिनिषेधसत्ता रचिता विनायकविभावसद्भवा विवाहेश्व महात्रिपुरसुन्दरीं मनसि भावये सन्ततम् विनिन्दे भिवाभरि विटसहस्रगरवाननां विनिरमज्जगत्रयिं विधुसमादमन्दस्मितां विबोधनपटिशयिं विनन्तसन्तते सत्वरं महात्रिपुरसुन्दरिं मनसि भावये सन्ततं विनानचरमणि विहितापादसेवा मुदा कुशाम् विशुद्धि सरसीरुहे कृतयजासनां सर्वदा महात्रिपुरसुन्दरीं मनसि भावये सन्ततं विरागजनन सेवितां विमलबुद्धिसन्दायिनीं विराधयी पूजितां विधिधरभुजोज्ज्वलाम् हरे विरञ्चिहरिसुन्दरी हलितचामराविजना महात्रिपुरसुन्दरीं मनसि भावये सन्ततं महातृपुरसुन्दरीं मनसि भावये सन्ततम् ऐं ह्रीं क्लीं महात्रिपुरसुन्दरी देव्यै नमो नमः ॐ ऐं ह्रीं क्लीं मनोज्ञमणिकुण्डला महिचक्रराजालयाम् मनो, महिचक्र मनो बुद्धिं विहारिणीं परशिवस्य वामा महाहरिमुखा मरप्रमतपादपीं गृहाम् महात्रिपुरसुन्दरीं मनसि भावये सन्ततं मतमुङ्गिपूजायां मथितपामसङ्घां जवा मदारुणीतलोचनां मदमुखानिवार्णिप्पिनीं मनसूयमीनां सदा स्थितिविहारिणीं मोदतो महात्रिपुरसुन्दरीं मनसि भावये सन्ततं विचित्रकविताप्रदां नवतु विलम्बं विना विधिरहरिवन्दितां विधिनिषेधसक्ता विनायकविभाव सद्भवा भिवायीश्वार्ययाम् महात्रिपुरसुन्दरिम् मनसि भावये सन्ततम् विनिन्दी भिवाभरे विटसहस्रगरवाननाम् विनिरमज्जगत्रयिम् विधुसमातमन्दस्मिताम् विभोधनपटिषयिम् विनन्त सत्वरम् िपुरसुन्दरीं मनसि भावये सन्ततं विनानचरमणि विहितापादसेवाम् मुदां विशालनयनाम्बुजां विधृतचापपाशाङ्कुशां विशुद्धिसरसिरुहे कृतयजासनां सर्वदा महात्रिपुरसुन्दरिं मनसि भावये सन्ततम् विरागजनन सेवितां विमलबुद्धिसन्दायिनीं विराधयी पूजितां विधिधरभुजोज्ज्वलां विरञ्चिहरिसुन्दरि कलितचामराविजनां महात्रिपुरसुन्दरीं मनसि भावये सन्ततं महात्रिपुरसुन्दरिं मनसि भावये सन्ततम् ऐं ह्रीं क्लीं महात्रिपुरसुन्दरी देव्यै नमो नमः ॐ ऐं ह्रीं क्लीं मनोज्ञमणिकुण्डला महिचक्रराजालयां मनोबुद्धिं विहारिणीं परशिवस्य वामा महाहरिमुखा मरप्रमतपादपीं गृहा महात्रिपुरसुन्दरीं मनसि भावये सन्ततं मदमुङ्गिपूजायां मथितपामसङ्घां जवा मदारुणीतलोचनां मदमुखानिवार्णिप्पिनीं मनसूयमीनां सदा स्थितिविहारिणीं मोदतो महात्रिपुरसुन्दरीं मनसि भावये सन्ततम् विचित्रकविताप्रदा नवतु विलम्बं विना विधिर हरिवन्दिता विधिनिषेधसक्ता रचिता विनायकविभावसुद्भवा भिवाजीश्व महात्रिपुरसुन्दरीं मनसि भावये सन्ततं विनिन्दिवा विटसहस्रगर्वाननाम् विनिरमज्जगत्रयिं विधुसमादमन्दस्मिता सत्वरं महात्रिपुरसुन्दरी मनसि भावये सन्तरमणि विहितापादसेवाम् मुदां विशालनयनाम्बुजां विधृतचापपाशाङ्कुशां कुशां विशुद्धिसरसीरुहे कृतयजासनां सर्वदा महात्रिपुरसुन्दरीं मनसि भावये सन्ततं विरागजननसेवितां विमलबुद्धिसन्दायिनीं विराधयी पूजितां विधिधरभुजोज्ज्वलां विरञ्चि हरि सुन्दरी कलितचामराविजनां महात्रिपुरसुन्दरिं मनसि भावये सन्ततम् महात्रिपुरसुन्दरीं मनसि भावये सन्ततम् ऐं ह्रीं क्लीं महात्रिपुरसुन्दरी देव्यै नमो नमः ॐ ऐं ह्रीं क्लीं मनोज्ञमणिकुण्डला महिचक्रराजालयाम् मनोबुद्धिं विहारिणीं परशिवस्य वामा महाहरिमुखा मरप्रमतपादपे गृहां महात्रिपुरसुन्दरीं मनसि भावये सन्ततं मदमुङ्गिपूजाया मथितपामसङ्घां जवां मदारुणीतलोचनां मदमुखा निवार्णिप्पिनीं मनस्सूयमीनां सदा स्थितिविहारिणीं मोदतु िपुरसुन्दरीं मनसि भावये सन्ततम् विचित्रकविताप्रदा नवतु विलम्बं विना विधिरहरिवर्दिता विधिनिषेधसत्ता रचिता विनायकविभावसुद्भवा विवाहेश्व महात्रिपुरसुन्दरिं मनसि भावये सन्ततम् विनिन्दे भिवाभरिं विटसहस्रगरवाननां विनिरमज्जगत्रयिं विधुसमादमन्दस्मितां विबोधनपटिशयिं विनन्तसन्तते सत्वरं महात्रिपुरसुन्दरिं मनसि भावये सन्ततं विनानचरमणि विहितापादसेवाम्बुदां विशालनयनाम्बुजाम् कुशाम विशुद्धि सरसी सर्वदा महात्रिपुसुंदरी मन से भावे सतत जनन सेविता विमलबुद्धिसंदयिनी विराधय पूजिताजोज्वला विरंची हरि सुंदरी हलित चाम विजना िपुरसुन्दरीं मनसि भावये सन्ततम् महात्रिपुरसुन्दरीं मनसि भावये सन्ततम् ऐं ह्रीं क्लीं महात्रिपुरसुन्दरी देव्यै नमो नमः ॐ ऐं ह्रीं क्लीं मनोज्ञमणिकुण्डला महिचक्रराजालयां मनोबुद्धिं विहारिणीं परशिवस्य वामा महाहरिमुखा मरप्रमतपादपीं गृहां महात्रिपुरसुन्दरीं मनसि भावये सन्ततं मतमुङ्गिपूजायाम् मथितपामसङ्घां जवा मदारुणीतलोचनां मदमुखानिवार्णिप्पिनीं मनस्सूयमीनां सदा स्थितिविहारिणीं मोदतो महात्रिपुरसुन्दरीं मनसि भावये सन्ततं विचित्रकविताप्रदां नवतु विलम्बं विना विधिर हरिवन्दिता विधिनिषेधसत्ता रचिता विभाव सद्भवा भिवाजीश्व महात्रिपुरसुन्दरीं मनसि भावये सन्ततं विनिन्दिवाभरे विठसहस्रगरवाननां विनिरमज्जगत्रयीं विधुसमातमन्दस्मिताम् विबोधनपटिसयिं विनन्तसन्तते सत्वरं महात्रिपुरसुन्दरी मनसि भावये सन्ततं विना विहितापादसेवाम्बुदा विशालनयनाम्बुजां विशुद्धि सरसीरुहे कृतयजासनां सर्वदा महात्रिपुरसुन्दरीं मनसि भावये सन्ततं विरागजनन सेवितां विमलबुद्धिसन्दायिनीं विराधयी पूजितां विधिधरभुजोज्ज्वलां विरञ्चि हरि सुन्दरि हलितचामराविजनां महात्रिपुरसुन्दरीं मनसि भावये सन्ततं महात्रिपुरसुन्दरीं मनसि भावये सन्ततम् ऐं ह्रीं क्लीं महात्रिपुरसुन्दरीदेव्यै नमो नमः